ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्यां द्वात्रिंशः पाठः। द्वात्रिंशः अकारान्तः पुल्लिङ्गः द्वात्रिंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। द्वात्रिंशः विशेषणं पाठः विशेष्यः। द्वौ च त्रिंशच्च द्वात्रिंशत् द्वात्रिंशतां पूरणः द्वात्रिंशः। 32वां पाठ सुशीलौ पुरुषौ। सुशीलौ अकारान्तः पुल्लिङ्गः सुशीलशब्दः प्रथमा विभक्तिः द्विवचनं। पुरुषौ अकारान्तः पुल्लिङ्गः पुरुषशब्दः प्रथमा विभक्तिः द्विवचनं। सुशीलौ विशेषणं पुरुषौ विशेष्यः। सुष्ठुशीलं यस्य सः सुशीलः तौ सुशीलौ। दो सुशील पुरुष। पुरा किल हस्तिनापुरे धर्मराजो नाम महात्मा नृपतिरासीत्। पुरा अव्ययः किल अव्ययः हस्तिनापुरे अकारान्तः नपुंसकलिङ्गः हस्तिनापुरशब्दः सप्तमे विभक्तिः एकवचनं। धर्मराजः अकारान्तः पुल्लिङ्गः धर्मराजशब्दः प्रथमा विभक्तिः एकवचनं। नाम अव्ययः महात्मा नकारान्तः पुल्लिङ्गः महात्मन् शब्दः प्रथमा विभक्तिः एकवचनं। नृपतिः इकारान्तः पुल्लिङ्गः नृपतिशब्दः प्रथमा विभक्तिः एकवचनम्। आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। धर्मराजः महात्मा विशेषणे नृपतिः विशेष्यः। धर्मेण राजते इति धर्मराजः। महान् आत्मा यस्य सः महात्मा। नृन् पाति इति नृपतिः। प्राचीन काल में हस्तिनापुर में धर्मराज नाम का महात्मा राजा था। नयेन सह राज्यम् अकरोत्। नयेन अकारान्तः पुल्लिङ्गः नय शब्दः तृतीया विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। राज्यम् अकारान्तः नपुंसकलिङ्ग राज्यशब्दः द्वितीया विभक्तिः एकवचनं। अकरोत् दुक्रियकरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। नीयते अनेन इति नयः। वह नीति से राज्य किया। भगवतः श्रीकृष्णस्य प्रियभक्तः स पालयति स्म मूर्तिमान् धर्म इव प्रजाः। भगवतः तकारान्तः पुल्लिङ्गः भगवत् शब्दः षष्ठी विभक्तिः एकवचनं। श्रीकृष्णस्य अकारान्तः पुल्लिङ्गः श्रीकृष्णशब्दः षष्ठी विभक्तिः एकवचनं। प्रियभक्तः अकारान्तः पुल्लिङ्गः प्रियभक्तशब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। पालयति पालरक्षणे धातुः लट्लकार प्रथमपुरुषः एकवचनं। स्म अव्ययः मूर्तिमान् तकारान्तः पुल्लिङ्गः मूर्तिमत् शब्दः प्रथमा विभक्तिः एकवचनं। धर्मः अकारान्तः पुल्लिङ्गः धर्मशब्दः प्रथमा विभक्तिः एकवचनं। इव अव्ययः प्रजाः आकारान्तः स्त्रीलिङ्गः प्रजाशब्दः द्वितीया विभक्तिः बहुवचनं। भगवतः विशेषणं श्रीकृष्णस्य विशेष्यः। सः विशेषणं प्रियभक्तः विशेष्यः। मूर्तिमान् विशेषणं धर्मः विशेष्यः। श्रीयुतः कृष्णः श्रीकृष्णः तस्य श्रीकृष्णस्य। प्रियश्चासौ भक्तश्च प्रियभक्तः। भगवान श्री कृष्ण का प्रिय भक्त वह मूर्तिमान धर्म के समान प्रजा का पालन करता था। भीमार्जुनौ नकुल सहदेवौ च तस्य चत्वारो भ्रातर आसन्। भीमार्जुनौ अकारान्तः पुल्लिङ्गः भीमार्जुन शब्दः प्रथमा विभक्तिः द्विवचनं। नकुल सहदेवौ अकारान्तः पुल्लिङ्गः नकुल सहदेव शब्दः प्रथमा विभक्तिः द्विवचनं। च अव्ययः तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं। चत्वारः संख्यावाची चतुर्शब्दः प्रथमा विभक्तिः बहुवचनं। भ्रातरः ऋकारान्तः पुल्लिङ्गः भ्रातृशब्दः प्रथमा विभक्तिः बहुवचनम्। आसन् असभुवि धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। चत्वारः विशेषणं भ्रातरः विशेष्यः। भीमश्च अर्जुनश्च भीमार्जुनौ नकुलश्च सहदेवश्च नकुल सहदेवौ। भीम अर्जुन नकुल और सहदेव
उसके 4 भाई थे। तेपि धर्मनिष्ठाः हरिभक्ताः रणधीराश्च ज्येष्ठभ्रातुराज्ञापालनपराः विष्णोश्चत्वारो भुजा इव अभवन्। ते सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनम् अपि अव्ययः धर्मनिष्ठाः अकारान्तः पुल्लिङ्गः धर्मनिष्ठशब्दः प्रथमा विभक्तिः बहुवचनं हरिभक्ताः अकारान्तः पुल्लिङ्गः हरिभक्तशब्दः प्रथमा विभक्तिः बहुवचनं रणधीराः अकारान्तः पुल्लिङ्गः रणधीरशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः ज्येष्ठभ्रातुः ऋकारान्तः पुल्लिङ्गः ज्येष्ठभ्रातृशब्दः षष्ठी विभक्तिः एकवचनम् आज्ञापालनपराः अकारान्तः पुल्लिङ्गः आज्ञापालनपरशब्दः प्रथमा विभक्तिः बहुवचनं विष्णोः उकारान्तः पुल्लिङ्गः विष्णुशब्दः षष्ठी विभक्तिः एकवचनं चत्वारः संख्यावाची चतुर्शब्दः प्रथमा विभक्तिः बहुवचनं भुजाः अकारान्तः पुल्लिङ्गः भुजशब्दः प्रथमा विभक्तिः बहुवचनम् इव अव्ययः अभवन् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः बहुवचनं चत्वारः विशेषणं भुजाः विशेष्यः धर्मे निष्ठा यस्य सः धर्मनिष्ठः ते धर्मनिष्ठाः हरौ भक्तिः यस्य सः हरिभक्तः ते हरिभक्ताः रणे धीरः रणधीरः ते रणधीराः ज्येष्ठश्चासो भ्राता च ज्येष्ठभ्राता तस्य ज्येष्ठभ्रातुः आज्ञायाः पालनम् आज्ञापालनम् आज्ञापालनम् एव परं यस्य सः आज्ञापालनपरः ते आज्ञापालनपराः वे भी धर्मनिष्ठ हरिभक्त रणधीर बड़े भाई के आज्ञा पालन में तत्पर विष्णु के 4 भुजाओं के समान हुए। धर्मराजस्य सर्वाः प्रजाः सुशीलाः सन्तुष्टाश्च स्वधर्मम् असेवन्त। धर्मराजस्य अकारान्तः पुल्लिङ्गः धर्मराजशब्दः षष्ठी विभक्तिः एकवचनं सर्वाः सर्वनाम स्त्रीलिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं प्रजाः आकारान्तः स्त्रीलिङ्गः प्रजाशब्दः प्रथमा विभक्तिः बहुवचनं सुशीलाः आकारान्तः स्त्रीलिङ्गः सुशीला शब्दः प्रथमा विभक्तिः बहुवचनं सन्तुष्टाः आकारान्तः स्त्रीलिङ्गः सन्तुष्टा शब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः स्वधर्मम् अकारान्तः पुल्लिङ्गः स्वधर्मशब्दः द्वितीया विभक्तिः एकवचनम् असेवन्त शेवरि सेवने धातुः लङ्लकार प्रथमपुरुषः बहुवचनं सर्वाः सुशीलाः सन्तुष्टाः विशेषणानि प्रजाः विशेष्यः स्वस्य धर्मः स्वधर्मः तं स्वधर्मम् धर्मराज की सारी प्रजाएं सुशील संतुष्ट और अपने धर्म का सेवन करते थे। तस्मिन् राज्ये कश्चन पुरुषः कदाचित् अन्यस्य क्षेत्रम् अक्रीणात्। तस्मिन् सर्वनाम नपुंसकलिङ्ग तत्शब्दः सप्तमी विभक्तिः एकवचनं राज्ये अकारान्तः नपुंसकलिङ्ग राज्यशब्दः सप्तमी विभक्तिः एकवचनं कश्चन अव्ययः पुरुषः अकारान्तः पुल्लिङ्गः पुरुषशब्दः प्रथमा विभक्तिः एकवचनं कदाचित् अव्ययः अन्यस्य सर्वनाम पुल्लिङ्ग अन्यत् शब्दः षष्ठी विभक्तिः एकवचनं क्षेत्रम् अकारान्तः नपुंसकलिङ्ग क्षेत्रशब्दः द्वितीया विभक्तिः एकवचनम् अक्रीणात् डुक्रिय द्रव्यविनिमये धातुः लङ्लकार प्रथमपुरुषः एकवचनं तस्मिन् विशेषणं राज्ये विशेष्यः कश्चन विशेषणं पुरुषः विशेष्यः। उस राज्य में कोई पुरुष किसी समय दूसरे के खेत को खरीदा। समुचितं मूल्यं तेन तदर्थं दत्तं। समुचितम् अकारान्तः नपुंसकलिङ्ग समुचित शब्दः प्रथमा विभक्तिः एकवचनं मूल्यम् अकारान्तः नपुंसकलिङ्ग मूल्यशब्दः प्रथमा विभक्तिः एकवचनं तेन सर्वनाम पुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनं तदर्थं अव्ययः दत्तम् अकारान्तः नपुंसकलिङ्ग दत्तशब्दः प्रथमा विभक्तिः एकवचनं समुचितं विशेषणं मूल्यं विशेष्यः।
मूलेन आनाम्यम मूल्यम, उसके द्वारा उसके लिए समुचित मूल्य दिया गया। तत्र व्यवसायम् अकरोत् स प्रतिदिनम् अनलसः, तत्र अव्ययः व्यवसायम्, अकारान्तः पुल्लिङ्गः, व्यवसायशब्दः द्वितीया विभक्तिः एकवचनम्, अकरोत् डुक्रियकरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं, सः सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं, प्रतिदिनम् अव्ययः अनलसः, अकारान्तः पुल्लिङ्गः, अनलसशब्दः प्रथमा विभक्तिः एकवचनं। वहाँ वह प्रतिदिन आलस्य रहित होकर व्यवसाय किया। बलिवर्दानां साहाय्येन भूमिमकृषत्, खनित्रेण च अखनत्। बलिवर्दानाम्, अकारान्तः पुल्लिङ्गः, बलिवर्दशब्दः षष्ठी विभक्तिः बहुवचनं, साहाय्येन, अकारान्तः नपुंसकलिङ्ग, साहाय्यशब्दः तृतीया विभक्तिः एकवचनं, भूमिम्, इकारान्तः स्त्रीलिङ्गः, भूमिशब्दः द्वितीया विभक्तिः एकवचनम्, अकृषत्, कृशविलेखने धातुः लङ्लकार प्रथमपुरुषः एकवचनं, खनित्रेण, अकारान्तः नपुंसकलिङ्ग, खनित्रशब्दः तृतीया विभक्तिः एकवचनं, च अव्ययः अखनत्, खनु अवधारणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। बैलों की सहायता से भूमि को जोता और सबल से खोदा। गच्छता कालेन स एकस्मिन् स्थले खोतायां गर्तायाम् अपश्यत् ताम्रकुम्भम्। गच्छता, तकारान्तः पुल्लिङ्गः, गच्छत् शब्दः तृतीया विभक्तिः एकवचनं, कालेन, अकारान्तः पुल्लिङ्गः, कालशब्दः तृतीया विभक्तिः एकवचनं, सः सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं, एकस्मिन्, सर्वनाम नपुंसकलिङ्ग एकशब्दः सप्तमी विभक्तिः एकवचनं, स्थले, अकारान्तः नपुंसकलिङ्ग, स्थलशब्दः सप्तमी विभक्तिः एकवचनं, खोतायाम्, आकारान्तः स्त्रीलिङ्गः, खोता शब्दः सप्तमी विभक्तिः एकवचनं, गर्तायाम्, आकारान्तः स्त्रीलिङ्गः, गर्ता शब्दः सप्तमी विभक्तिः एकवचनं, अपश्यत्, त्रिशिर् प्रेक्षणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं, ताम्रकुम्भम्, अकारान्तः पुल्लिङ्गः, ताम्रकुम्भशब्दः द्वितीया विभक्तिः एकवचनं। गच्छता विशेषणं, कालेन विशेष्यः, एकस्मिन् विशेषणं, स्थले विशेष्यः, खोतायां विशेषणं, गर्तायां विशेष्यः। ताम्रस्य कुम्भः, ताम्रकुम्भः, तं ताम्रकुम्भम्। कुछ समय के बाद वह एक स्थान पर गहरे खड्डे में तांबे के घड़े को देखा। तेन किंचित विस्मितो भूत्वा स तं कुंभम उदहरत्। तेन, सर्वनाम नपुंसकलिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं, किंचित अव्ययः, विस्मितः, अकारान्तः पुल्लिङ्गः, विस्मितशब्दः प्रथमा विभक्तिः एकवचनं, भूत्वा अव्ययः, सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं, तं, सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं, कुम्भम्, अकारान्तः पुल्लिङ्गः, कुम्भशब्दः द्वितीया विभक्तिः एकवचनं, उदहरत्, उत्पूर्वक हरि हरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। उससे थोड़ा विस्मित होकर वह उस घड़े को बाहर निकाला। तस्मिन् महार्घाणि रत्नानि सुवर्णस्य बहूनि नाणकानि च दृष्ट्वा सः अचिन्तयत्। तस्मिन्, सर्वनाम पुल्लिङ्ग तत् शब्दः सप्तमी विभक्तिः एकवचनं, महार्घाणि, अकारान्तः नपुंसकलिङ्ग, महार्घ शब्दः द्वितीया विभक्तिः बहुवचनं, रत्नानि, अकारान्तः नपुंसकलिङ्ग, रत्नशब्दः द्वितीया विभक्तिः बहुवचनं, सुवर्णस्य, अकारान्तः नपुंसकलिङ्ग, सुवर्णशब्दः षष्ठी विभक्तिः एकवचनं, बहूनि, सर्वनाम नपुंसकलिङ्ग बहुशब्दः द्वितीया विभक्तिः बहुवचनं, नाणकानि, अकारान्तः नपुंसकलिङ्ग, नाणकशब्दः द्वितीया विभक्तिः बहुवचनं, च अव्ययः, दृष्ट्वा अव्ययः, सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं, अचिन्तयत्, चिति संजाने धातुः लङ्लकार प्रथमपुरुषः एकवचनं, महार्घानि विशेषणं, रत्नानि विशेष्यः।
बहूनि विशेषणं नानकानि विशेष्यः। महान् अर्घः यस्य तत् महार्घम, तानि महार्घानि। उसमें बहुमूल्य रत्नों को और सोने के बहुत सारे सिक्कों को देखकर उसने सोचा, अहो विपुलमेतद् द्रव्यम, अहो अव्ययः विपुलम। अकारान्तः नपुंसकलिंग विपुल शब्दः प्रथमा विभक्ति एकवचनम एतत्। सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्ति एकवचनम। द्रव्यम अकारान्तः नपुंसकलिंग द्रव्य शब्दः प्रथमा विभक्ति एकवचनम। विपुलम एतत् विशेषणे द्रव्यम विशेष्यः। ओहो यह धन बहुत सारा है। परम नैतन्मदीयम इति, परम अव्ययः न अव्ययः एतत्। सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्ति एकवचनम। मदीयम अकारान्तः नपुंसकलिंग मदीय शब्दः प्रथमा विभक्ति एकवचनम इति अव्ययः। पर यह मेरा नहीं। ततस्तं कुंभं गृहीत्वा स क्षेत्रस्य मूलस्वामिनो गृहम् अगच्छत्। प्रत्यवदच्च तं। ततः अव्ययः तं। सर्वनाम पुल्लिंग तत् शब्दः द्वितीया विभक्तिः एकवचनम। कुंभम अकारान्तः पुल्लिंगः कुंभ शब्दः द्वितीया विभक्तिः एकवचनम। गृहीत्वा अव्ययः सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनम। क्षेत्रस्य अकारान्तः नपुंसकलिंग क्षेत्र शब्दः षष्ठी विभक्तिः एकवचनम। मूलस्वामिनः नकारान्तः पुल्लिंगः मूलस्वामिन् शब्दः षष्ठी विभक्तिः एकवचनम। गृहम् अकारान्तः नपुंसकलिंग गृह शब्दः द्वितीया विभक्तिः एकवचनम। अगच्छत् गम्लृ गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनम। प्रत्यवदत् प्रतिपूर्वक वद व्यक्तायं वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनम। च अव्ययः तं। सर्वनाम पुल्लिंग तत् शब्दः द्वितीया विभक्तिः एकवचनम। तं विशेषणं कुंभं विशेष्यः। उसके बाद उस घड़े को लेकर वह खेत के मूल स्वामी के घर गया और उससे बोला, भो आर्य मया क्रीतं भवतः क्षेत्रम। भो अव्ययः आर्य अकारान्तः पुल्लिंगः आर्य शब्दः संबोधन प्रथमा विभक्तिः एकवचनम। मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनम। क्रीतम् अकारान्तः नपुंसकलिंग क्रीत शब्दः प्रथमा विभक्तिः एकवचनम। भवतः तकारान्तः पुल्लिंगः भवत् शब्दः षष्ठी विभक्तिः एकवचनम। क्षेत्रम् अकारान्तः नपुंसकलिंग क्षेत्र शब्दः प्रथमा विभक्तिः एकवचनम। क्रीतम विशेषणम क्षेत्रम विशेष्यः। हे आर्य मैंने आपका खेत खरीदा। तत्र एष कुंभो लब्धः। तत्र अव्ययः एषः सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम। कुंभः अकारान्तः पुल्लिंगः कुंभ शब्दः प्रथमा विभक्तिः एकवचनम। लब्धः अकारान्तः पुल्लिंगः लब्ध शब्दः प्रथमा विभक्तिः एकवचनम। एषः लब्धः विशेषणे कुंभः विशेष्यः। वहाँ यह घड़ा प्राप्त किया। भवतः एव अयं न तु मम। भवतः तकारान्तः पुल्लिंगः भवत् शब्दः षष्ठी विभक्तिः एकवचनम एव अव्ययः। अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनम। न अव्ययः तु अव्ययः मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनम। यह आपका ही है न कि मेरा। एनं गृह्णातु भवान्। एनं सर्वनाम पुल्लिंग एतत् शब्दः द्वितीया विभक्तिः एकवचनम। गृह्णातु ग्रह उपादाने धातुः लोट् लकार मध्य लोट् लकार प्रथमपुरुषः एकवचनम। भवान् तकारान्तः पुल्लिंगः भवत् शब्दः प्रथमा विभक्तिः एकवचनम। इसको आप स्वीकार कीजिए। ततः अपरः पुरुषो अभाषत। ततः अव्ययः अपरः अकारान्तः पुल्लिंगः अपर शब्दः प्रथमा विभक्तिः एकवचनम। पुरुषः अकारान्तः पुल्लिंगः पुरुष शब्दः प्रथमा विभक्तिः एकवचनम। अभाषत भाषा व्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनम। अपरः विशेषणम पुरुषः विशेष्यः। उसके बाद दूसरा पुरुष बोला, नैतद्युक्तं वयस्य न अव्ययः एतत्। सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम। युक्तम् अकारान्तः नपुंसकलिंग युक्त शब्दः प्रथमा विभक्तिः एकवचनम। वयस्य अकारान्तः पुल्लिंगः
वयस्य शब्दः, संबोधन प्रथमा विभक्तिः एकवचनं। वयसा तुल्यः वयस्यः। हे मित्र, यह युक्त नहीं। मया विक्रीतं तत् क्षेत्रं। मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं। विक्रीतम् अकारान्तः नपुंसकलिङ्ग विक्रीत शब्दः प्रथमा विभक्तिः एकवचनं। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। क्षेत्रम् अकारान्तः नपुंसकलिङ्ग क्षेत्र शब्दः प्रथमा विभक्तिः एकवचनं। मेरे द्वारा वह खेत बेचा गया। न किमपि तत्रस्थम् अधुना मदीयं भवति। न अव्ययः किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः तत्रस्थम् अकारान्तः नपुंसकलिङ्ग तत्रस्थ शब्दः प्रथमा विभक्तिः एकवचनम्। अधुना अव्ययः मदीयम् अकारान्तः नपुंसकलिङ्ग मदीय शब्दः प्रथमा विभक्तिः एकवचनं। भवति भूसत्तायां धातुः लट् लकार प्रथमपुरुषः एकवचनम्। अब वहाँ का मेरा कुछ भी नहीं होता है। अयं कुंभो भवत एव भाग्यवतः। अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं। कुंभः अकारान्तः पुल्लिंगः कुंभ शब्दः प्रथमा विभक्तिः एकवचनं। भवतः तकारान्तः पुल्लिंगः भवत् शब्दः षष्ठी विभक्तिः एकवचनम्। एव अव्ययः भाग्यवतः तकारान्तः पुल्लिंगः भाग्यवत् शब्दः षष्ठी विभक्तिः एकवचनम्। अयं विशेषणं कुंभः विशेष्यः। यह घड़ा भाग्यवान आपका ही है। प्रथमः पुरुषः पुनरवदत्। प्रथमः अकारान्तः पुल्लिंगः प्रथम शब्दः प्रथमा विभक्तिः एकवचनं। पुरुषः अकारान्तः पुल्लिंगः पुरुष शब्दः प्रथमा विभक्तिः एकवचनं। पुनः अव्ययः अवदत्। वदव्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। प्रथमः विशेषणं पुरुषः विशेष्यः। पहले पुरुष ने फिर बोला, क्रीतं मया क्षेत्रं न पुनरन्तस्थं द्रव्यं। क्रीतम् अकारान्तः नपुंसकलिङ्ग क्रीत शब्दः प्रथमा विभक्तिः एकवचनं। मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं। क्षेत्रम् अकारान्तः नपुंसकलिङ्ग क्षेत्र शब्दः प्रथमा विभक्तिः एकवचनं। न अव्ययः पुनः अव्ययः अन्तस्थम् अकारान्तः नपुंसकलिङ्ग अन्तस्थ शब्दः प्रथमा विभक्तिः एकवचनं। द्रव्यम् अकारान्तः नपुंसकलिङ्ग द्रव्य शब्दः प्रथमा विभक्तिः एकवचनं। मेरे द्वारा खेत खरीदा गया, न कि अंदर का धन। तस्मात् भवान् गृह्णातु एनं कुंभं। तस्मात् सर्वनाम नपुंसकलिङ्ग तत् शब्दः सप्तमी पंचमी विभक्तिः एकवचनं। भवान् तकारान्तः पुल्लिङ्गः भवत् शब्दः प्रथमा विभक्तिः एकवचनं। गृह्णातु ग्रह उपादाने धातुः लोट् लकार प्रथमपुरुषः एकवचनं। एनं सर्वनाम पुल्लिङ्ग एतत् शब्दः द्वितीया विभक्तिः एकवचनं। कुंभम् अकारान्तः पुल्लिङ्गः कुंभ शब्दः द्वितीया विभक्तिः एकवचनं। उसीलिए इस घड़े को आप स्वीकार कीजिए। द्वितीयः पुरुषः आह मा एवं। द्वितीयः अकारान्तः पुल्लिङ्गः द्वितीय शब्दः प्रथमा विभक्तिः एकवचनं। पुरुषः अकारान्तः पुल्लिङ्गः पुरुष शब्दः प्रथमा विभक्तिः एकवचनम्। आह ब्रूय व्यक्तायां वाचि धातुः लट् लकार प्रथमपुरुषः एकवचनं। मा अव्ययः एवं अव्ययः। द्वितीयः विशेषणं पुरुषः विशेष्यः। दूसरा पुरुष नहीं ऐसा बोलता है। संदेह एव अत्र वर्तते। संदेहः अकारान्तः पुल्लिङ्गः संदेह शब्दः प्रथमा विभक्तिः एकवचनं। एव अव्ययः अत्र अव्ययः वर्तते वृत्तुवर्तने धातुः लट् लकार प्रथमपुरुषः एकवचनं। यहाँ संदेही ही है। तस्मात् आवां नृपतिं प्रति गच्छावः। तस्मात् सर्वनाम नपुंसकलिङ्ग तत् शब्दः पंचमी विभक्तिः एकवचनम्। आवां सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः द्विवचनं। नृपतिम् इकारान्तः पुल्लिङ्गः नृपति शब्दः द्वितीया विभक्तिः एकवचनं। प्रति अव्ययः गच्छावः गम्लृ गतौ धातुः लट् लकार उत्तमपुरुषः द्विवचनं। उसीलिए हम दोनों
राजा की ओर चलते हैं। अस्मिन् संदेहे नृपस्य वचनं प्रमाणम्। अस्मिन् सर्वनाम पुल्लिंग इदं शब्दः सप्तमी विभक्तिः एकवचनं, संदेहे अकारान्तः पुल्लिङ्गः, संदेहः शब्दः सप्तमी विभक्तिः एकवचनं, नृपस्य अकारान्तः पुल्लिङ्गः नृपशब्दः षष्ठी विभक्तिः एकवचनं, वचनम् अकारान्तः नपुंसकलिङ्ग वचनशब्दः प्रथमा विभक्तिः एकवचनं, प्रमाणम् अकारान्तः नपुंसकलिङ्ग प्रमाणशब्दः प्रथमा विभक्तिः एकवचनम्। अस्मिन् विशेषणं संदेहे विशेष्यः। इस संदेह में राजा का वचन प्रमाण है। ततस्तौ धर्मराजं प्रति आगच्छताम्। ततः अव्ययः तौ सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः द्विवचनं, धर्मराजम् अकारान्तः पुल्लिङ्गः धर्मराजशब्दः प्रथमा द्वितीया विभक्तिः एकवचनं, प्रति अव्ययः आगच्छताम् आङ् पूर्वक गम्लरि गतौ धातुः, लङ् लकार प्रथमपुरुषः द्विवचनम्। उसके बाद वे दोनों धर्मराज की ओर आए। तयोर्वृत्तान्तं श्रुत्वा सः नृपः अवदत्। तयोः सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः द्विवचनं, वृत्तान्तम् अकारान्तः पुल्लिङ्गः वृत्तान्तशब्दः द्वितीया विभक्तिः एकवचनं, श्रुत्वा अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं, नृपः अकारान्तः पुल्लिङ्गः नृपशब्दः प्रथमा विभक्तिः एकवचनम्, अवदत् वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। वृत्तस्य अन्तः वृत्तान्तः, तं वृत्तान्तम्। उन दोनों के वृत्तांत को सुनकर वह राजा बोला, अहो सुशीलौ खलु एतौ पुरुषौ। अहो अव्ययः सुशीलौ अकारान्तः पुल्लिङ्गः सुशीलशब्दः प्रथमा विभक्तिः द्विवचनं, खलु अव्ययः एतौ सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः द्विवचनं, पुरुषौ अकारान्तः पुल्लिङ्गः पुरुषशब्दः प्रथमा विभक्तिः द्विवचनं। सुशीलौ एतौ विशेषणे, पुरुषौ विशेष्यः। ओहो ये दोनों पुरुष सुशील हैं। द्रव्यलोभेन एतौ न मोहितौ। द्रव्यलोभेन अकारान्तः पुल्लिङ्गः द्रव्यलोभशब्दः तृतीया विभक्तिः एकवचनं, एतौ सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः द्विवचनं, न अव्ययः मोहितौ अकारान्तः पुल्लिङ्गः मोहितशब्दः प्रथमा विभक्तिः द्विवचनम्। एतौ विशेषणं, मोहितौ विशेष्यः। ये दोनों द्रव्य के लोभ से मोहित नहीं हुए। भाग्यवान खलु अहम यस्य प्रजाः एतादृश्यो धर्मनिष्ठाः वर्तन्ते। भाग्यवान तकारान्तः पुल्लिङ्गः भाग्यवत् शब्दः प्रथमा विभक्तिः एकवचनं, खलु अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं, यस्य सर्वनाम पुल्लिङ्ग यत् शब्दः षष्ठी विभक्तिः एकवचनं, प्रजाः आकारान्तः स्त्रीलिङ्गः प्रजाशब्दः प्रथमा विभक्तिः बहुवचनं, एतादृश्यः ईकारान्तः स्त्रीलिङ्गः एतादृशी शब्दः प्रथमा विभक्तिः बहुवचनं, धर्मनिष्ठाः आकारान्तः स्त्रीलिङ्गः धर्मनिष्ठा शब्दः प्रथमा विभक्तिः बहुवचनं, वर्तन्ते वृत्तुवर्तने धातुः लट् लकार प्रथमपुरुषः बहुवचनम्। एतादृश्यः धर्मनिष्ठाः विशेषणे प्रजाः विशेष्यः। मैं भाग्यवान हूँ जिसकी प्रजाएं इस प्रकार धर्मनिष्ठ हैं। भो आर्यौ प्रीतोऽस्मि भवतोः सदाचारेण। भो अव्ययः आर्यौ अकारान्तः पुल्लिङ्गः आर्यशब्दः संबोधन प्रथमा विभक्तिः द्विवचनं, प्रीतः अकारान्तः पुल्लिङ्गः प्रीतशब्दः प्रथमा विभक्तिः एकवचनम्, अस्मि असभुवि धातुः लट् लकार उत्तमपुरुषः एकवचनं, भवतोः तकारान्तः पुल्लिङ्गः भवत् शब्दः षष्ठी विभक्तिः द्विवचनं, सदाचारेण अकारान्तः पुल्लिङ्गः सदाचारशब्दः तृतीया विभक्तिः एकवचनम्। हे आर्यों, आप दोनों के सदाचार से मैं प्रसन्न हूँ। भवतोर् न कोऽपि एतद् द्रव्यं ग्रहीतुम् इच्छति। भवतोः तकारान्तः पुल्लिङ्गः भवत् शब्दः सप्तमी विभक्तिः द्विवचनं, न अव्ययः कः सर्वनाम पुल्लिङ्ग तत् शब्दः
सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः एतत् सर्वनाम नपुंसकलिंग किम् एतत् शब्दः द्वितीया विभक्तिः एकवचनं द्रव्यम् अकारान्तः नपुंसकलिंग द्रव्य शब्दः द्वितीया विभक्तिः एकवचनं ग्रहीतुम् अव्ययः इच्छति इषु इच्छायां धातुः लट् लकार प्रथमपुरुषः एकवचनम् एतत् विशेषणं द्रव्यं विशेष्यः। आप दोनों में से कोई भी इस द्रव्य को लेना नहीं चाहता है। न नाहमपि तद् ग्रहीतुम् इच्छामि। न अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं ग्रहीतुम् अव्ययः इच्छामि इषु इच्छायां धातुः लट् लकार उत्तमपुरुषः एकवचनम् मैं भी उसको लेना नहीं चाहता हूँ। अप्यस्ति किञ्चिदपत्यं भवतोः इति अपि अव्ययः अस्ति असभुवि धातुः लट् लकार प्रथमपुरुषः एकवचनं किञ्चित् अव्ययः अपत्यम् अकारान्तः नपुंसकलिंग अपत्यशब्दः प्रथमा विभक्तिः एकवचनं भवतोः तकारान्तः पुल्लिङ्गः भवत् शब्दः षष्ठी विभक्तिः द्विवचनम् इति अव्ययः। किञ्चित् विशेषणम् अपत्यं विशेष्यः। क्या आप दोनों का कोई संतान है? प्रथमः पुरुषः अस्ति मम एकः पुत्रो अत्र भवतां कृपया। अस्ति असभुवि धातुः लट् लकार प्रथमपुरुषः एकवचनं मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनम् एकः सर्वनाम पुल्लिंग एकशब्दः प्रथमा विभक्तिः एकवचनं पुत्रः अकारान्तः पुल्लिङ्गः पुत्रशब्दः प्रथमा विभक्तिः एकवचनम् अत्र अव्ययः भवतां तकारान्तः पुल्लिङ्गः भवत् शब्दः षष्ठी विभक्तिः बहुवचनं कृपया आकारान्तः स्त्रीलिङ्गः कृपा शब्दः तृतीया विभक्तिः एकवचनम् एकः विशेषणं पुत्रः विशेष्यः। आपकी कृपा से मेरा एक पुत्र है। द्वितीयः पुरुषः अस्ति च मम एका कन्या देवपादानां कृपया। अस्ति अव्ययः अस्ति असभुवि धातुः लट् लकार प्रथमपुरुषः एकवचनं च अव्ययः मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनम् एका सर्वनाम स्त्रीलिंग एकशब्दः प्रथमा विभक्तिः एकवचनं कन्या आकारान्तः स्त्रीलिङ्गः कन्या शब्दः प्रथमा विभक्तिः एकवचनं देवपादानाम् अकारान्तः पुल्लिङ्गः देवपादशब्दः षष्ठी विभक्तिः बहुवचनं कृपया आकारान्तः स्त्रीलिङ्गः कृपा शब्दः तृतीया विभक्तिः एकवचनम् एका विशेषणं कन्या विशेष्यः। देवस्य पादः देवपादः तेषां देवपादानां देवपादों की कृपा से मेरी एक कन्या है। धर्मराजः दिष्ट्या परमं भाग्यम् एतयोरपत्ययोः। दिष्ट्या इकारान्तः स्त्रीलिङ्गः दिष्टिशब्दः तृतीया विभक्तिः एकवचनं परमम् अकारान्तः नपुंसकलिंग परमशब्दः प्रथमा विभक्तिः एकवचनं भाग्यम् अकारान्तः नपुंसकलिंग भाग्यशब्दः प्रथमा विभक्तिः एकवचनम् एतयोः सर्वनाम पुल्लिंग एतत् शब्दः षष्ठी विभक्तिः द्विवचनम् अपत्ययोः एतयोः सर्वनाम नपुंसकलिंग एतत् शब्दः षष्ठी विभक्तिः द्विवचनम् अपत्ययोः अकारान्तः नपुंसकलिंग अपत्यशब्दः षष्ठी विभक्तिः द्विवचनम् एतयोः विशेषणम् अपत्ययोः विशेष्यः। परमं विशेषणं भाग्यं विशेष्यः। सौभाग्य से इन दोनों के संतानों का परम भाग्य है। सुलभ एव निर्णयो अधुना। सुलभ अकारान्तः पुल्लिङ्गः सुलभ शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः निर्णयः अकारान्तः पुल्लिङ्गः निर्णय शब्दः प्रथमा विभक्तिः एकवचनम् अधुना अव्ययः सुलभः विशेषणं निर्णयः विशेष्यः। सुखेन लभ्यः सुलभः। अब निर्णय सुलभ ही है। भवतोः कन्यापुत्रयोर्विवाहो भवतु। भवतोः तकारान्तः पुल्लिङ्गः भवत् शब्दः षष्ठी विभक्तिः द्विवचनं कन्यापुत्रयोः अकारान्तः पुल्लिङ्गः कन्यापुत्रशब्दः षष्ठी विभक्तिः द्विवचनं विवाहः अकारान्तः पुल्लिङ्गः विवाहशब्दः प्रथमा विभक्तिः एकवचनं भवतु भूसत्तायां धातुः लोट् लकारं प्रथमपुरुषः एकवचनं कन्या च पुत्रश्च कन्यापुत्रौ तयोः कन्यापुत्रयोः। आप दोनों की कन्यापुत्रों का विवाह होवे। गृह्णीतां च तौ दंपती एव इदं द्रव्यं
गृह्णीतां। ग्रह उपादाने धातुः लोट् लकार प्रथमपुरुषः द्विवचनं च अव्ययः तौ सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमाविभक्तिः द्विवचनं दम्पती। पुल्लिङ्ग नित्य द्विवचनान्तशब्दः एव अव्ययः इदं सर्वनाम नपुंसकलिङ्ग इदं शब्दः द्वितीया विभक्तिः एकवचनं द्रव्यम् अकारान्तः नपुंसकलिङ्ग द्रव्यशब्दः द्वितीया विभक्तिः एकवचनं तौ विशेषणं दम्पती विशेष्यः इदं विशेषणं द्रव्यं विशेष्यः जाया च पतिश्च दंपती। वे दोनों दंपति ही इस धन को स्वीकार करें। पुरुषौ अहो कौशलं महाराजानां निर्णयस्य अहो अव्ययः कौशलम् अकारान्तः नपुंसकलिङ्ग कौशलशब्दः प्रथमाविभक्तिः एकवचनं महाराजानाम् अकारान्तः पुल्लिङ्गः महाराजशब्दः षष्ठी विभक्तिः बहुवचनं निर्णयस्य अकारान्तः पुल्लिङ्गः निर्णयशब्दः षष्ठी विभक्तिः एकवचनम्। ओहो महाराज के निर्णय की कुशलता। अनुगृहीतौ स्वः अनुगृहीतौ अकारान्तः पुल्लिङ्गः अनुगृहीत शब्दः प्रथमा विभक्तिः द्विवचनं स्वः असभुवि धातुः लट् लकार उत्तमपुरुषः द्विवचनं हम दोनों अनुगृहीत हुए। सर्वथा प्रमाणं देववचनं सर्वथा अव्ययः प्रमाणम् अकारान्तः नपुंसकलिङ्ग प्रमाणशब्दः प्रथमा विभक्तिः एकवचनं देववचनम् अकारान्तः नपुंसकलिङ्ग देववचनशब्दः प्रथमा विभक्तिः एकवचनं। देव का वचन सब प्रकार से प्रमाण है। आचारः परमो धर्मः आचारः परमं तपः आचारः परमं ज्ञानम् आचारात् किं न साध्यते। आचारः अकारान्तः पुल्लिङ्गः आचारशब्दः प्रथमा विभक्तिः एकवचनं परमः अकारान्तः पुल्लिङ्गः परमशब्दः प्रथमा विभक्तिः एकवचनं धर्मः अकारान्तः पुल्लिङ्गः धर्मशब्दः प्रथमा विभक्तिः एकवचनं आचारः परमम् अकारान्तः नपुंसकलिङ्ग परमशब्दः प्रथमा विभक्तिः एकवचनं तपः सकारान्तः नपुंसकलिङ्ग तपस्शब्दः प्रथमा विभक्तिः एकवचनं आचारः परमम् अकारान्तः नपुंसकलिङ्ग परमशब्दः प्रथमा विभक्तिः एकवचनं ज्ञानम् अकारान्तः नपुंसकलिङ्ग ज्ञानशब्दः प्रथमा विभक्तिः एकवचनं आचारात् अकारान्तः पुल्लिङ्गः आचारशब्दः पंचमी विभक्तिः एकवचनं किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनं न अव्ययः साध्यते। साध संसिद्धौ धातुः लट् लकार प्रथमपुरुषः एकवचनं परमः विशेषणं धर्मः विशेष्यः परमं विशेषणं तपः विशेष्यः परमं विशेषणं ज्ञानं विशेष्यः। आचार परम धर्म है आचार परम तप है आचार परम ज्ञान है आचार से क्या नहीं सिद्ध होता है। उदारस्य तृणं वित्तं शूरस्य मरणं तृणं जिताक्षस्य तृणं भोगो निस्पृहस्य तृणं जगत्। उदारस्य अकारान्तः पुल्लिङ्गः उदारशब्दः षष्ठी विभक्तिः एकवचनं तृणम् अकारान्तः नपुंसकलिङ्ग तृणशब्दः प्रथमा विभक्तिः एकवचनं वित्तम् अकारान्तः नपुंसकलिङ्ग वित्तशब्दः प्रथमा विभक्तिः एकवचनं शूरस्य अकारान्तः पुल्लिङ्गः शूरशब्दः षष्ठी विभक्तिः एकवचनं मरणम् अकारान्तः नपुंसकलिङ्ग मरणशब्दः प्रथमा विभक्तिः एकवचनं तृणम् अकारान्तः नपुंसकलिङ्ग तृणशब्दः प्रथमा विभक्तिः एकवचनं जिताक्षस्य अकारान्तः पुल्लिङ्गः जिताक्षशब्दः षष्ठी विभक्तिः एकवचनं तृणम् अकारान्तः नपुंसकलिङ्ग तृणशब्दः प्रथमा विभक्तिः एकवचनं भोगः अकारान्तः पुल्लिङ्गः भोगशब्दः प्रथमा विभक्तिः एकवचनं निस्पृहस्य अकारान्तः पुल्लिङ्गः निस्पृहशब्दः षष्ठी विभक्तिः एकवचनं तृणम् अकारान्तः नपुंसकलिङ्ग तृणशब्दः प्रथमा विभक्तिः एकवचनं जगत् तकारान्तः नपुंसकलिङ्ग जगत् शब्दः प्रथमा विभक्तिः एकवचनं। जितानि अक्षानि येन सः जिताक्षः तस्य जिताक्षस्य निर्गता स्पृहा यस्य सः निस्पृहः तस्य निस्पृहस्य। उदार का वृत्त
वीर का मरण, जिसने इंद्रियों को जीत लिया उसका भोग, जिसकी इच्छा चली गई, ऐसे व्यक्ति का जगत तृण के समान है। यथा देशस्तथा भाषा, यथा राजा तथा प्रजाः, यथा भूमिस्तथा तोयं, यथा बीजं तथा अंकुरः। यथा अव्ययः, देशः अकारान्तः पुल्लिङ्गः देशशब्दः प्रथमा विभक्तिः एकवचनं, तथा अव्ययः भाषा आकारान्तः स्त्रीलिङ्गः भाषाशब्दः प्रथमा विभक्तिः एकवचनं, यथा अव्ययः राजा नकारान्तः पुल्लिङ्गः राजन् शब्दः प्रथमा विभक्तिः एकवचनं, तथा अव्ययः प्रजाः आकारान्तः स्त्रीलिङ्गः प्रजाशब्दः प्रथमा विभक्तिः बहुवचनं, यथा अव्ययः भूमिः इकारान्तः स्त्रीलिङ्गः भूमिशब्दः प्रथमा विभक्तिः एकवचनं, तथा अव्ययः तोयम् अकारान्तः नपुंसकलिङ्गः तोयशब्दः प्रथमा विभक्तिः एकवचनं, यथा अव्ययः बीजम् अकारान्तः नपुंसकलिङ्गः बीजशब्दः प्रथमा विभक्तिः एकवचनं, तथा अव्ययः अंकुरः अकारान्तः पुल्लिङ्गः अंकुरशब्दः प्रथमा विभक्तिः एकवचनं। जैसा देश वैसी भाषा, जैसा राजा वैसी प्रजा, जैसी भूमि वैसा पानी, जैसा बीज वैसा अंकुर। इति 32 पाठः।